अस्तु मान्यः। मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानुभावुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः परमात्मने। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। आम्, वयम् अमरकोशः इत्याख्यं ग्रन्थं तत्र पठन्तः स्मः। अस्य ग्रन्थस्य प्रथमस्य काण्डस्य प्रथमस्य स्वर्गवर्गस्य अस्माकं क्रमे चतुर्विंशः पाठः गतपाठः प्रवृत्तः। इदानीं तावत् पञ्चविंशः पाठः अस्माकं क्रमे भविष्यति। गते पाठे मदनादीनि कानिचन नामानि कामदेवस्य पठितानि। मदनः मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पको नङ्गः कामः पञ्चशरः स्मृतः इति। अग्रिमः श्लोकः भवति सम्बरारिर्मनसिजः कुसुमेषुरन्यजः पुष्पधन्वा रतिपतिर्मकरध्वज आत्मभूः ब्रह्मसूर्विश्वकेतुः स्यात् इति। इति एतानि नामानि एतेन पद्येन पठनीयानि वर्तन्ते। सा तत्र हा श्लोकात् ऊर्ध्वम् अत्र भागः अन्यस्य श्लोकस्य सप्तविंशस्य श्लोकस्यापि अत्र कश्चन भागः अस्ति। अतः क्रमशः पश्यामः। सम्बरारिः इति व्याख्यानं प्रति गच्छामः। तत्र पश्यन्तु। सम्बरस्य अरिः षष्ठी तत्पुरुषसमासः अस्ति। कश्चन क्लेशः एव नास्ति। सम्बरस्य अरिः सम्बरारिः। तत्र सम्बरशब्दस्य बहवः अर्थाः भवन्ति। सम्बरशब्दस्य यद्यपि अत्र पश्यन्तु क्लीबं तु सम्बरं नीवौ बौद्धव्रतविशेषयोः विशेषे पुंसि दैत्यस्य मत्स्यस्य हरिणस्य च इति दन्त्यादौ रभसः। एतादृशाः बहवः अर्थाः अत्र वर्तन्ते। तत्र संयमः इत्यपि अर्थः भवति सम्बरशब्दस्य। वाचस्पत्यं यदि वयं पश्यामः संयमार्थेऽपि सम्बरशब्दः प्रयुक्तः वर्तते। तर्हि सा तु प्रसिद्धिः अस्ति एव। सम्बरस्य एषः शत्रुः भवति, संयमस्य शत्रुः भवति। तत्र सम्ब इति धातोः अरन् इति प्रत्ययः वाचस्पत्ये उक्तः अस्ति। सवि धातुः स्यात् सेदित्वात् नुमि सति सम्बरन् सम्बर इति अरन् इति नित् नकारस्य इति संज्ञायाम् अर इति अवशिष्यते सम्बर। ततः एवं तत्र अवगन्तव्यम्। अरिशब्दः तु अस्माभिः पूर्वमपि चर्चितः वर्तते। ऋ धातोः औणादिके इन् प्रत्यये सति अरिशब्दः सिद्धः भवति शत्रुर्थे। षष्ठी तत्पुरुषसमासः सम्बरारिः इत्यत्र भवति इति तु अस्माभिः चर्चितमेव। क्षणमेकम्। हा, अग्रिमः शब्दः संवारः नादघोष तदपि हा, हा, एतत् अ- सः तु संबर संवारः, सः तु संवारः, एषः तु संबरः। ब इति वयोर् अभेदः इति किमपि अस्ति खलु। हा, अस्ति अस्ति।
परन्तु सः तु संवारः इति। अस्तु सम् उपसर्गो वृधातोः घञ् प्रत्यये सति अपि सः प्रयोगः तु सिद्ध्येत। तत्र अ, तस्मिन् अस्मिन् च भेदः अस्ति, यद्यपि भवयोरभेदः इति अस्ति अन्येषु व्याकरणेषु। अस्तु पाणिनीयव्याकरणे तत् सूत्रं नास्ति, परन्तु एषः तु संवरः, सः संवारः, अपि च तत्र वकारः श्रूयते। यद्यपि भवयोरभेदः इति अङ्गीक्रियते सत्यं, तथापि एवम् अत्र किञ्चित् महोदय, अत्र अस्पदसन्धेः। तालव्यषकारः अस्ति खलु? मम पुस्तके अ, तालव्यषकारः अस्ति। तालव्यः अस्ति वा? आम्, पाठभेदः भवितुमर्हति। अस्तु अस्तु। तथा चेत् तया दृष्ट्या अपि व्युत्पत्तेः समन्वयनं भवितुमर्हत्येव। व्युत्पत्तिः तु कथञ्चिदपि शक्यते, तत्र क्लेशः नास्ति। अत्रापि क्वचित् अत्र पश्यन्तु, संवरं सलिले पुंसि मृगदैत्यविशेषयोः इति। तालव्यादिः अपि अस्य धातुः, अस्य पाठः वर्तते। तत्र शमि धातोः इत्यादिना अचित्यपि मुकुटः, तत्र शं धातुं पुरस्कृत्य संवरः शब्दः साधितः वर्तते इत्यपि अस्ति। सम्यक्, आम् अस्तु। महोदय, धन्यवादः। हा, अग्रिमः शब्दः सम्बरारिः मनसिजः। अत्र पश्यन्तु, शृङ्गाररूपेण मनसि जायते। हम्म, मनसि एव जायते खलु कामः। तत्र उक्तं खलु गीतायां, ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते, सङ्गात् सञ्जायते कामः। नाम सङ्गात् कामः जायते सत्यं, परन्तु सङ्गः ध्यायतो विषयान् पुंसः, ध्यायतो विषयान् पुंसः कथमस्ति अग्रे? सङ्गस्तेषु जायते महोदय। सङ्गः तेषु विषयेषु सङ्गः जायते, नाम आरम्भः तु मनसि एव जातः खलु, उत्पत्तेः आरम्भः तु मनसि एव जातः, मूले तु मनः एव अस्ति कामस्य। अतः तत्र शृङ्गारोत्पादकानि अष्टविधानि मैथुनानि उक्तानि सन्ति मनुस्मृतौ, स्मृतिग्रन्थेषु। तेषां सङ्गे आगत्य निश्चयेन मनसि शृङ्गारोत्पत्तिः, शृङ्गाररूपेण अस्य उत्पत्तिः जायते। अतः मनः तत्र मूलम्। अपि च यद्यपि मनसि तु सर्वविधं जायते, उत्तममपि दुष्टमपि सर्वविधम्। अत एव मनः एव कारणं मनुष्याणां, मनः एव मनुष्याणां कारणं बन्धमोक्षयोः इत्यपि श्रूयते खलु। उत्तमे मार्गे मनः नयति चेत् तर्हि मोक्षः, अधमे मार्गे नयति चेत् तर्हि बन्धनम्। अस्तु, तर्हि मनस् इति उपपदे सति, मनसि सप्तम्यन्ते उपपदे सति जनधातोः सप्तम्याञ्जनेर्डः इत्यनेन डप् प्रत्ययो भवति। मनस, मनस इ, ईकस्य नी प्रत्ययस्य इ अवशिष्यते, मनस इ जन ड, ड एतस्य अ अवशिष्यते, मनस इ जन अ। पुनः टेः इत्यनेन जन इत्यत्र विद्यमानस्य टि भागस्य लोपः भवति। मनस इ जन अ, मनस, मनस् इ जन, क्षन्तव्यं, मनस इ ज अ, यतः टेः तु लोपः कृतः खलु, तर्हि मनस इ ज। इदानीमत्र सुपोधातुप्रातिपदिकयोः इत्यनेन ङेः लुक् प्राप्नोति, परन्तु तत्पुरुषे कृतिबहुलम् इत्यनेन सूत्रेण अलुक् भवति, नाम ङी प्रत्ययः न लुप्यते। अतः मनस इ मनसि ज, मनसि जा विभक्तिकार्ये कृते मनसि जः रामशब्दवत् रूपाणि भवन्ति।
लुकितु मनोजः नाम तत्पुरुषे कृते बहुलम् इत्यनेन लुक् भवति इत्यपि एकः पक्षः, लुक् न भवति इत्यपि एकः पक्षः। यस्मिन् पक्षे न भवति तस्मिन् पक्षे मनोजः इत्यपि भवति कामदेवार्थे। तर्हि मनस् ज सकारस्य रुत्वं केन हसि च उत्वं मनो ज विभक्तिकार्ये कृते मनोजः इति सिद्ध्यति। ततः महोदय तत्र अकारः तद्धितप्रत्ययः वा? नैव महोदय, एषः कृतप्रत्ययः भवति। अत्र पश्यतु, तृतीयाध्यायः सूत्रसङ्ख्या दत्ता अस्ति 3297। तद्धितप्रत्ययाः सर्वेपि चतुर्थे पञ्चमे च अध्याये सन्ति स्त्रीप्रत्ययान् विहाय तद्धिताः इति अधिकारात्। अकारान्तं करणीयम् इति कृत्वा वा? न न न, तथा नास्ति। तर्हि अकारः एवमेव योजनीयं भवति। न न न न, तत् जनेर्डः पुरुषे। इति डप् प्रत्ययः कृतः खलु। ओ अस्तु अस्तु, जनेर्डः। अस्तु, अत्र धन्यवादः। पश्यतु, जनेर्डः डप् प्रत्ययस्य अ अवशिष्यते, डकारस्य इति संज्ञा भवति। डित् अस्ति एष महोदय महोदय प्रधान। क्षम्यतां महोदय पङ्कं जायते इति प्रकृतसूत्रेण महोदय कुत्र? पङ्कं जायते पङ्का, एवं पङ्कात् जायते, पङ्के जायते इति अन्ते जायते पङ्कजः पङ्क सप्तम्यां जनेर्ड। ड अग्रिमः अस्ति इति कृत्वा टेः लोपः वा? डित् डित् अस्ति, अतः टेः इत्यनेन लोपः अस्तु अस्तु। तथा भवति। तथा कुसुमेषुः अग्रिमं नाम अस्ति। कुसुमानि इषवः यस्य, एवं खलु, नाम कुसुमानि अर्थात् पुष्पाणि, इषवः अर्थात् बाणाः अस्य भवन्ति। अतएव सुन्दराणि सुन्दराणि पुष्पाणि आकृत्या मनोहराणि, अतएव मनोहराणि नाम मनः हरन्ति। तानि कामप्रचोदकानि सन्ति, कामदेवस्य कार्यम् इतोपि सरलं कुर्वन्ति इति लोकतः अपि सिद्धमस्ति। अतः कुसुम शब्दः बहुव्रीहि अस्ति। कुसुम शब्दः तु कुसधातोः उम इति औणादिके प्रत्यये कृते अपि साधितः दृश्यते वाचस्पत्यादिषु। अग्रे यदा अमरकारः मूले, अमरकोशकारः मूले चर्चां करिष्यति तदा एव द्रक्ष्ये। ईषु शब्दः अपि अग्रे यद्यपि आगमिष्यति, सामान्यतया यदि कोशे पश्यामः चेत् ईष्यते हिंस्यते अनेन इति। ईश धातो उप्रत्ययः ह्रस्वश्च तस्य भवति उणादिसूत्रैरेव। ईश धातोः ईकारस्य ह्रस्वः ईकारः भवति। एतदपि यदा आगमिष्यति तदा चिन्तयिष्यामि। अतः कुसुमानि अर्थात् पुष्पाणि अस्य बाणाः भवन्ति, तैः प्रहरति इति। अतएव तत्र यथा विष्णोः मोहिनी अवतारः जातः, तदा सः अवताररूपा सा महिला विविधम् अलङ्करणं कृत्वा पुष्पाणि धृत्वा मोहयति राक्षसम्। अस्तु, ततः अग्रे अस्ति अन्यजः इति अस्ति। अनन्यजः, क्षन्तव्यम्, अनन्यजः इति अस्ति। तत्र पश्यन्तु, अत्र पश्यन्तु, नास्ति अन्यत् अस्मात् इति अन्यः, अथवा अविद्यमानः अन्यः अस्मात् इति अनन्यः। नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इत्यनेन अत्र बहुव्रीहि समासः अवगन्तव्यः। यथा नास्ति पुत्रः यस्य सः अपुत्रः, तद्वत् अविद्यमानः पुत्रः यस्य सः अपुत्रः, अविद्यमानम् अन्यत् यस्मात्, अर्थात् यस्मात् अन्यत् किमपि नास्ति इति, तस्य एव सर्वम् अंशभूतं, तस्य एव प्रपञ्चनम् इदं, सः एव सर्वम्, अन्यत् किमपि नास्ति। सः कः? सः विष्णुः। सः अनन्यः कः? विष्णुः। न अन्यः अनन्यः, नाम आदौ नाम अनन्यः इत्यत्र बहुव्रीहि समासः उच्यते। अनन्यात् जातः अनन्यजः,
एवं खलु अत्रापि तदेव पूर्वदेव अनन्ये उपपदे सति तत्र जनेर्डः इति डप् प्रत्ययः भवति योगविभागेन नाम अन्यथा सप्तम्यन्ते उपपदे सत्येव जनेर्डः इति भवेत् खलु अतः योगविभागेन डप् प्रत्ययः वक्तव्यः इति चिन्तयामि अत्र न लिखितं परन्तु तथैव साधनीयम् अन्यः प्रकारः कोऽपि भवद्भिः दृश्यते चेत् सूचयन्तु अस्तु हा तर्हि अनन्य जन ड ड एतस्य अ अवशिष्यते पूर्वदेव टेः लोपः अनन्य ज अ अनन्यज ततः विभक्तिकार्ये कृते अनन्यजः इति प्रयोगः सिद्धः भवति सम्यक् तर्हि पश्य विष्णोः सकाशात् तस्य उत्पत्तिः मन्यते स्यात् पौराणिकः प्रसङ्गः विष्णोः सकाशात् जातः अतः अनन्यजः तदेव यथा इदानीं पश्यन्तु सृष्टेः विष्णोः सृष्टेः रचयिता खलु विष्णुः तस्य सृष्टौ रचनायां बहुविधाः तस्य कर्मचारिणः सन्ति ये सृष्टेः रचनां कारयन्ति तेषु कर्मचारिषु एकः कर्मचारी कामदेवः अपि अस्ति यस्य भूतेषु प्रवृत्तिः भवति विशिष्य मैथुनी सृष्टिः यत्र भवति तत्र तु तस्य महद्योगदानम् अस्ति अतः एषः कर्मचारी विष्णोः सकाशादेव जातः अस्ति इति भावेन अत्र तत्र समन्वयनं कर्तुं शक्यते अन्यदपि उक्तमस्ति मनसः अन्यस्मात् न जायते इति नाम मनसः एव जायते मनसः भिन्नः यः अस्ति तस्मात् न जायते इति इत्यपि काचित् व्युत्पत्तिः उच्यते तथा चेत् पूर्वम् उक्ता या व्युत्पत्तिः तस्य विरोधः भवति नाम विष्णोः अनन्यः कः विष्णुः अथवा मनः एव विष्णुः इति करणीयं तर्हि यदि मनसः अन्यस्मात् न जायते इति व्युत्पत्तिः यदि वक्तव्या अतः उभयथापि तत्र समन्वयनं भवितुमर्हति शब्दानाम् अर्थान्तराणि स्वीकरणीयानि स्युः तावदेव अस्तु ततः अग्रे पुष्पधन्वा इति साधयामः अधुना पुष्पं धनुः अस्य इति विग्रहं कथयति समीचीनम् धनुः इत्यत्र मूलशब्दः कः भवति धनुस् सकारान्तः पश्चात् तस्य षत्वं भवति धनुष् इति जायते परन्तु अधुना तु मूलतः धनुस् इति सकारान्तः एषः शब्दः अवगन्तव्यः पुष्पं धनुः अस्य इति विग्रहे बहुव्रीहिः भवति पुष्पधनुस् इति स्थिते एकं सूत्रमस्ति अत्र पश्यन्तु वा संज्ञाया इति अनङ् अनेन सूत्रेण अनङ् इति प्रत्ययः भवति अनङः अन् अवशिष्यते समीचीनम् अतः वा संज्ञायामिति सूत्रं वदति धनुस् इतः पूर्वम् अष्टाध्याय्यां सूत्रं भवति धनुषश्च धनुस् इति शब्दस्य अन्तिमस्य सकारस्य स्थाने अनङ् आदेशः भवति कः आदेशः भवति अनङ् अनङः अन् अवशिष्यते तर्हि पुष्पधनुस् इति अस्ति खलु स्थितिः पुष्पधनुस् इत्यत्र यः अन्तिमः सकारः अस्ति तस्य सकारस्य स्थाने अन् भवति का स्थितिः जाता पुष्पधनु अन् यणसन्धिं कुर्वन्तु धनु एतस्य उकारस्य स्थाने वकारं कुर्वन्तु का स्थितिः जाता पुष्पधन्वन् जाता वा न वा पुष्पधन्वन् शब्दस्य
तथा रूपाणि भवन्ति। यथा राजन् शब्दस्य रूपाणि भवन्ति। राजा राजानो राजानः, पुष्पधन्वा पुष्पधन्वानो पुष्पधन्वानः, पुष्पधन्वानं पुष्पधन्वानो पुष्पधन्वनः इत्यादीनि रूपाणि अस्य भवन्ति। सम्यक्। तत्र पुष्पशब्दस्य विषये तु चर्चा अग्रे भविष्यति। सामान्यतया वदामः चेत् पुष्पविकसने इति धातुः एव भवति। तस्मात् अच् प्रत्ययं वा घयं वा यथा यथा योग्यम् अर्थं मनसि कृत्य प्रत्ययं कृत्वा पुष्पशब्दः साध्यते। अच् प्रत्ययः दृश्यते वाचस्पत्यादिषु। अस्तु, ततः अग्रे महोदय, क्षम्यतां महोदय। आम् महोदय, अत्र यः पुष्पधन्वन् इति शब्दः हम्म, प्राप्नोति, हम्म, महोदय, अत्र राजन्वत् भवन्ति महोदय सर्वाणि रूपाणि। आम् महोदय, न संयोगात् वमन्तात् इति अत्र भसंज्ञायां सत्यां हम्म। तत्र अकारलोपः नास्ति न महोदय, यथा यज्वन् अस्ति महोदय। धन्वन्, हा। क्वचित् भेदः स्यात्। प्रथमा एकवचने तु समानः एव अस्ति खलु। प्रथम एकवचने अभसंज्ञायां सत्यां तत्र समानम्। हा, हा। अन्यत्र भेदः स्यात्। तत्र भसंज्ञा आश्रितं कार्यं पश्यन्तु। अतः अतः वस्तुतः यथा यज्वन् अस्ति तद्वत् न महोदय। आमां, यज्वन् इति वत्। हा, न सत्यं संयोगात् महोदय। द्वमन्तात् इति व्यवस्था तत्र अवगन्तुं शक्यते। हा, सम्यक्, धन्यवादः। उत्तमम् अवधानं कृतं भवता, उत्तमम्। हा, ततः रतिपतिः अत्र पश्यन्तु। अत्र षष्ठी तत्पुरुषसमासः भवति, क्लेशः एव नास्ति। रतेः पतिः, कामदेवस्य पत्नी रतिः इति प्रसिद्धा। रम् धातोः क्तिन् प्रत्यये सति रतिः इति शब्दः सिद्ध्यते। अनुनासिकस्य मकारस्य लोपः भवति। ततः पतिशब्दः तु पादधातोः डति प्रत्ययान्तः अस्माभिः बहुवारं चर्चितः। रतिपति षष्ठी समासः भवति। अग्रिमं नाम पश्यन्तु, मकरध्वजः। अत्र मकरध्वजः इति शब्दान्तरैः गते पाठे चर्चा जाता। अत्र पश्यन्तु, मीनकेतनः। अत्र मीन शब्दात् अस्माभिः मकरार्थः स्वीकृतः, केतनः ध्वजार्थे स्वीकृतः। तदेव अत्र शब्दान्तरैः उक्तमस्ति, मकरध्वजः। तत् पश्यन्तु, मकरः ध्वजः अस्य, सः मकरध्वजः भवति। तर्हि मकरः अत्र मम विषम, म अर्थात् विषम, विषार्थे मम इति शब्दः प्रयुज्यते। कीरति इति मकरः, नाम विषं सर्वत्र प्रसारयति यः सः मकरः इति वाचस्पत्ये दृश्यते। अस्तु, तर्हि ध्वजशब्दः तु पूर्वम् अस्माभिः चर्चितः एव, न चर्चितः। केतनशब्दः ध्वजार्थे भवति इति चर्चितम्। ध्वज प्राय धातुरपि अस्ति खलु, सत्यं, गत्यर्थकः धातुरेव अस्ति। तस्मात् अच् प्रत्यये सति ध्वजशब्दः साधयितुं शक्यते। समस्तपद पदे अस्ति। पृथक्तया ध्वजशब्दः यदा अमरकोशकारेण पठिष्यते तदा अस्य ससूत्रं चर्चां करिष्यति व्याख्याता मूले एव। आत्मभू, अत्र पश्यन्तु, आत्मना भवति। तर्हि आत्मना इति तृतीयान्ते उपपदे भूधातुः क्विप् प्रत्ययः भवति, भुवः। क्विप्, क्विप्पः सर्वलोपः भवति। तर्हि आत्म भू विभक्तिकार्ये कृते आत्मभूः, आत्मभुवौ, आत्मभुवः इत्यादीनि रूपाणि भवन्ति। समीचीनम्। ब्रह्मभूः, ब्रह्मसूः, पश्यन्तु, अत्र पश्यन्तु, ब्रह्म कोऽर्थः, तपः।
ब्रह्म एतस्य एकः अर्थः तपः अपि। ब्रह्मणं वा सुवति। सुवति नाम चालयति। शु प्रेरणे प्रेरणार्थकः धातुः। शोपदेश धात्वादेशस्य साहित्यनेन शु एतस्य सकारस्य शकारस्य सकारः भवति सु। ब्रह्मन् इत्यत्र न लोपः भवति। ब्रह्मसु विभक्तिकार्ये कृते ब्रह्मसूः नाम कश्चन वर्षात् आरभ्य इन्द्रियनिग्रहं कृत्वा सम्यक् तपश्चरणं कुर्वन् अस्ति, स्वाध्यायं कुर्वन् अस्ति, प्रतिदिनं गायत्री जपानुष्ठानादिकं विहाय सर्वविधम् मैथुनस्य त्यागं कृत्वा ईश्वरतत्त्वे विलीनः अस्ति, तादृशमपि चालयति। तथा कामदेवस्य शक्तिः प्रबला भवति। अतः ब्रह्मसूः इत्युच्यते। विश्वकेतुः अग्रिमं नाम विश्वकेतुः एषः अस्ति। पश्यन्तु, विश्वस्मिन् केतुरस्य पताकायां द्वितो केतुर्ग्रहोत्पातादिलक्ष्मसु नाम पताकादिषु नाम ध्वजादिषु अर्थेषु केतुशब्दः प्रयुज्यते। तत्र विश्वशब्दस्तु विषधातोः क्वन् प्रत्यये कृते सिद्ध्यति अणुनादिके। केतुः प्रायः कित् धातुः अस्ति वा इति भाति। पश्यामः एकवारं, वाचस्पत्यं पश्यन् अस्मि। चायः की चायुर्धातुः अस्ति अत्र, तस्य की आदेशः भवति, ततः तुन् प्रत्ययः भवति। धातोः गुणः केतुः। अस्तु, इमानि कामदेवस्य 21 नामानि। समीचीनम्। इदानीं महोदयस्य प्रश्नाः सन्ति चेत् स्वीकुर्वन्तु, अन्यथा महोदयस्य प्रश्नं अहं प्रश्नान् अपि विचारयिष्यामि, यान् महोदयः रजनीश्वर्यः समूहे स्थापितवान् अस्ति। आम्, तत्र भवतः प्रश्नः मदि इति पृथक्तया भुवादिगणीयः धातुः अपि अस्ति वा? मदि हर्षग्लेपनयोः मदि हर्षे भवतः एतयोः धातोः कृते अर्थः भिन्नप्रकारेण सूचितः। किमर्थम्? न, एकः तु भवता यत् प्रेषितं तत्तु दिवादिगणस्य प्रेषितं खलु। एक भवतः स्क्रीन्शाट् यत् प्रेषितं तत्र मदि भुवादिगणीयः एकः, दिवादिगणीयः च अपरः। किं भवता भुवादिगणीये गणे अपि वारद्वयम् एषः धातुः दृष्टः? महोदय, सिद्धार्थ कौमुदीकारः अपि च बालमनोरमाकारः एवं वदति दिवादि भवादिगणे भिन्नः मदि धातु न अस्ति। भुवादिगणे आम् आम् महोदय, यः धातु दिवादिगणीय अस्ति सा सा धातुः एव विशेष अर्थे अनुवाद रूपेण भवादिगणे पुनः पाठितः। अच्छा। नहीं महोदय, यदि व्यथोलिटि सूत्रं पश्यामः न महोदय, तत्र साक्षात् तत्त्वं महोदय। कौमुद्यां वा? आमां, कौमुदीकारः अपि महोदय, बालमनोरमाकारः व्याख्याने अपि। पश्यामि। अष्टाध्यायी.com मध्ये न महोदय, एक निमिषः, किं सूत्रं न महोदय, सिद्धान्तकौमुदी, हा अत्र पश्यतु महोदय, अधः गच्छतु किञ्चित्, यत्र किञ्चित् अपि अधः महोदय, श्रापाके अपि अग्रे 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 अत्र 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 महोदय, अत्र एक निमिषं महोदय, स्वन् इति प्राक् अस्ति। तस्य प्राक् महोदय मध्ये स्वन् अत्र अस्ति। अस्ति। मदयति अत्र अस्ति। अत्र अत्र पश्यतु महोदय, अत्र मदि हर्षग्लेपनयोः लेपनं दैन्यं दैवादिगस्य मित्वार्थोऽयमनुवादः।
अत्र दैवादिकस्य नाम दिवादिगण अत्र पश्यतु, क्षम्यतां महोदय, अत्र पश्यतु अन्तिमं यः शब्दः अस्ति न महोदय, अन्यत्र मादयति चिति विकारम् उत्पाद्यति इत्यर्थः। क्षणमेकं पठामि पठामि आम्। मदिहर्षग्लेपनयोः अस्तु ग्लेपनं दैन्यं दैवादिगस्य मित्वार्थः यमनुवादः अस्तु नाम दैवादिगणया पठितः सः मित् अपि भवतु तदर्थमत्र पठितम् अत्र पठिताः केचन धातवः मितः सन्ति इत्यर्थः नाम मित्सु एषः धातुः पठितः अस्ति समीचीनं तर्हि मित्वार्थे मित् मित् नाम मित्सु पाठः अस्य किमर्थं करणीयः तत्र मदधातोः यदा णिच् भवति तदा उपधा वृद्धिः जायते मादयति इति भवेत् तर्हि उपधा वृद्ध्या मकारोत्तरवर्ती यः अकारः लब्धः तस्य ह्रस्वः अकारः भवति तदर्थं दैवादिकस्य मदिधातोः अत्र मित्सु मित्वार्थम् अनुवादः नाम पुनः पाठः कृतः वर्तते मितां ह्रस्वः इति वा? तदेव हर्षेति लेपेति वा इत्यर्थः अन्यत्र मादयेत् नाम हर्षार्थात् ग्लेपनार्थात् च भिन्नार्थे तु मादयति इति भवत्येव नाम अनयोः अर्थयोः एव अस्य मित्वम् इति अस्ति चित्तविकारम् उत्पादयति इत्यर्थः हा तर्हि किमपि नास्ति तत्र अत्र तर्हि रूपाणि अस्य वस्तुतः दिवादिगणवत् रूपाणि, हा, भविष्यन्ति हा, न तत्तु सत्यं महोदय, अष्टाध्यायी.com मध्ये किं कृतं महोदय, तत्र यः बहवः दोषाः अपि सन्ति महोदय एकत्र यः यः भवादिगणे मदि धातु दत्ता न महोदय, तत्र शपि परे अपि रूपाणि रूपाणि उक्तानि सन्ति उक्तानि महोदय। तत्तु क्षणं महोदय यदि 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 मितां ह्रस्व इत्यनेन एव तत्र तो महोदय निच् प्रसङ्गः न महोदय। आमामां मदि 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 हर्ष हाँ। अत्र भ्वादिगणे तत्र मदुदिनं पश्यतु महोदय, एतानि रूपाणि कथं एतत्तु प्राप्तुं। एतदेवमस्ति वस्तुतः नीलेश बोडास् महोदय अत्र सः साफ्ट्वेर् इंजीनियर् अपि अस्ति संस्कृतज्ञः अपि अस्ति कार्यं चलति अत्र एतेन तथा अस्य सर्च् इञ्जिन् क्रियेट् कृतमस्ति यदि सः भुवादिगणे यद् तत्र किमुच्यते प्रोग्रामिङ्ग् कोडिङ्ग् तथा कृतवान् अस्ति हाँ। भुवादिगणे यदि सः कमपि धातुं स्थापयति यदि चिन्तयतु सः अत्र रुधादिगणस्य रुध् धातुं स्थापयेत् तर्हि अस्य वेब्सैट् सर्च् इञ्जिन् अथवा वेब्सैट् प्रोग्रामिङ्ग् स्वयमेव तत् सिस्टम् गृहीत्वा रुध् धातोः रोधति रोधत रोधन्ति इति रूपाणि निर्मास्यति अवगच्छति वा अस्तु अस्तु हा महोदय। रुधादिगणस्य तेन सर्च् इञ्जिनं तथा कृतमस्ति श्नं विकरणसहितं निर्मितमस्ति अतः तत्र रुणद्धि रुन्धर् एतादृशानि रूपाणि तत्र भविष्यन्ति अतः एतत् अहं चिन्तयामि परिष्करणीयं स्यात् इति चिन्तयामि मदति मदतः मदन्ति इति परिष्करणीयं स्यात् इति चिन्तयामि यतोहि महोदय, परन्तु एकः विषयः इतोपि अस्ति एकक्षणं धातुसङ्ख्या अत्र प्रदत्ता सम्यगेव सम्यगेव अस्मिन् विषये एकवारं काशिकाकारः अपि द्रष्टव्यः भवान् रिक्ते समये अनुसन्धानं करोतु व्यथो लिठि लिटि अत्र तु नास्ति परन्तु नास्ति महोदय, काशिकायाम् अन्यत्र कुत्रचित् भवितुम् अर्हति मदति अहम् अन्वेषणं हा करिष्यामि महोदय। कौमुदिकारस्य विवेचनानुसारं तु एतावदेव ज्ञायते यत् शब्दिकरणार्थं मद्धातुः भ्वादिगणे न पठितः परन्तु मित्वार्थः एव पठितः वस्तुतः अन्यानि सर्वाणि कार्याणि अस्य दिवादिगणवदेव भविष्यन्ति इति कौमुद्या स्पष्टः अस्ति विषयः महोदय, अहं जनार्दन महोदयेन कृतः किमिति जनार्दन महोदयेन कृतः धातु रूप नंदिनी हा हा अपि च कृदन्त रूप नंदिनी हम्म इति पुस्तके द्वे हम्म अपि अन्वेषणं कृता हा महोदय। कृदन्त रूप नंदिनी इति पुस्तके हम्म तत्र साक्षात् लिखिता, हम्म यथा अत्र लिखिता तद्वत् तत्रैव
तत्रपि लिखितं महोदय। तत्र किन्तु वस्तुतः तत्र हा, क्रमः एव नूतनः, सर्वं कौमुदीतः ऊर्ध्वं वस्तुतः किमपि नास्ति। अस्तु, तत्र न महोदय, किन्तु तत्र यः भवादिगणे भिन्नरीत्या धातु उक्तः, तत्र धातुरूप नन्दिनी इति पुस्तके न दत्ता, अच्छा, किन्तु किन्तु धातुरूप नन्दिनी इति पुस्तके मदति मदता दत्तः। संस्कृतभारत्याः पुस्तके वा? अहम् एवं मन्ये, आं महोदय, आं महोदय। मदति मदतः मदन्ति इति तत्र दत्तं यदि अस्ति। किन्तु महोदय, हम्म, तत्र धातुबोधः इति अन्तिमबिन्दु पश्यतु। तत्र अन्तर्गणः पुषादिः शमादिः गणः दिवादिः इति दत्तमस्ति। कुत्र कुत्र पुषादि। हा। कुत्र महोदय, न कुत्र महोदय, महोदय? न अत्र महोदय यदि धातु धातु अत्र महोदय कर्तृ इति यः रक्तवर्णेन न महोदय, तत् घाटयतु अन्ते अन्ते महोदय दत्तम्, अन्ते अन्ते धातुबोधः। धातुबोधः इन्फार्मेशन् हा। औपदेशिकं मदि हर्षग्लेपनयोः इञ्ज एवमित्वार्थानुवादः अग्लेपनं पाठः अस्ति हा। न महोदय, अयं धातु तो दिवादिगणीय महोदय, यदि न भवादिगणीय, यदि दिवादिगणीय धातुम् उद्घाटयतु तत्र महोदय अहं मन्ये दत्ता महोदय। शमादि महोदय, शमादि अन्तर्गण पुषादि तो तत्र दिवादिगणे अन्तर्भाविता न महोदय। अत्र द्रष्टव्यमिति वदति वा भवान्? अत्र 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 उपरि अपि दत्तं महोदय, रक्तवर्णे। पुषादि क्षमादि। तत्र तु सत्यं महोदय, तेन कारणेन माद्यति इति रूपाणि प्राप्नुवन्ति शन प्रत्यय परतः। पुषादिः शमादिः तत्तु सत्यं महोदय, किन्तु मितां ह्रस्व इत्यस्य प्रयोजनं तु अस्ति महोदय निच् प्रत्यय परे। णिचि णिचि परन्तु मित् तत् णिचि अपि ह्रस्व तदा खलु यदा सः मित् भविष्यति। मित्वार्थं भुवादिगणे पाठः कृतः अस्ति आम् मित्सु। आम् महोदय, पुनः महोदय एकम् अन्य प्रश्नः अपि मनसि उद्भवति महोदय, यदि निच् परता एव निच् परता एव धातूनां ह्रस्वमस्ति, तर्हि महोदय तस्य आवश्यकता काः भवादिगणीय अन्तर्भूत भुवादिगणे एषः एकः एव मित् नास्ति खलु। भुवादिगणे अपि एकः अन्तर्गणः अस्ति यत्र केचन मितः पठिताः वर्तन्ते। न महोदय, तत्तु सत्यं। मम चिन्तनम् एवम् अस्ति महोदय, गणविभागः किमर्थं कृतं? विकरणप्रत्ययस्य कृते कृतं न महोदय। हाँ, विकरणप्रत्ययस्य कृते अपि कृतं, विकरणप्रत्ययस्य कृते एव इति हाँ प्रायः प्रायः वक्तुं आया शक्यते। तो यदि यदि निच् प्रसङ्गः अस्ति, हम्म, निच् प्रसङ्गे तो महोदय विकरणप्रत्ययस्य प्रयोगः एव नास्ति। णुच् प्रत्यये विकरणस्य प्रयोगः नास्ति। हाँ चुरादि गणीय हाँ, धातु णिच् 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 स्वार्थे भवति अथवा प्रेरणार्थे भवति। प्रेरणार्थे भवति चेदपि महोदय विकरणप्रत्ययस्य णिजन्तात् प्रयोगः विकरणः भवति। हाँ। तो तर्हि महोदय तस्य आवश्यकता अस्ति महोदय, भवादिगणे मध्ये स्थापनीयं, स्थापनस्य कृते। हाँ, इदानीम् पृथग् रूपेण निच् प्रकरणे इत्येव न महोदय अस्मिन् गणे। तद् एकक्षणम्। इदानीम् अत्रत्य व्यथोलिटि इत्यत्र सिद्धान्तकौमुदीं पश्यामि। अत्र आत्मनोर्माकार अपि महोदय समानरीत्या चिन्तनं कृतं। तत् सत्यं, परन्तु अहम् अत्र किम् इदानीं जिज्ञासां करोमि यत् एषः अस्ति खलु दैवादिकस्य मित्वार्थः अयम् अनुवादः इत्युक्तं खलु। तर्हि अत्र केचन धातवः ये पठिताः सन्ति ते मितः तु न सन्ति। अत्र मितां प्रसङ्गः तु नास्ति। महोदय अत्र मितामेव अस्ति महोदय, घटादिप्रसङ्गः अस्ति, मितामेव अस्ति। घटादयः सन्ति खलु एते। आमां यस्, तदर्थं महोदय घट आदि या अन्तर्गणः अस्ति। हाँ तत् श्रूयताम्, वदामि वदामि वदामि। घट आदि घट अन्तर्गणः धातोः संख्यां वदतु कौमुद्याम्।
घटादि महोदय अस्मिन् अस्य प्राक् सूत्रं पश्यतु महोदय कौमुदी लिखितं न महोदय अस्य प्राक् सूत्रं पश्यतु एकक्षणं तासि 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 हा, च एकक्षणं लिटि घट इत्यदेव स्वीकरोतु भवान् घटचेष्टायां भुवादिः कर्तरि कर्तरि हा घटते घटेते घटन्ते इत्यादयः प्रयोगाः अपेक्षिताः अणिजन्ताः तदर्थम् अनुचित एतेषां पाठः भुवादिगणे कृतः सम्यक् अपि च येषु धातुषु घटादिषु ये धातवः सन्ति तेषु धातुषु क्वचिदेव एतादृशी व्यवस्था अस्ति यथा मद धातु मध्ये आगतः समीचीनं यद्यपि तत्र एकक्षणाय एतद् अङ्गीकुर्मः अथवा तथैव स्यात् अपि यत् मद धातोः विकरणप्रत्ययः शप् न भवति अपि तु शन्नेव भवति षण्विकरणः एव सः तथापि सः अत्र गणे किमर्थं पठितः घटादित्वसम्पादनाय घटादित्वं किमर्थं तस्य स्यात् घटादयो मितः इति मित्वसम्पादनाय मित्वात् ह्रस्वः भवति तर्हि घटादीनां सर्वेषामपि अत्र गणे पाठः किमर्थः करणीयः णिच् प्रकरणे एव करणीयः इति चेत् घटादयः ये धातवः सन्ति तेभ्यः सर्वेभ्यः केवलः णिच् एव भवति णिच् भिन्नः प्रत्ययः न भवति इति नास्ति अतः एक तीर से दो निशाने हैं यहाँ पर सूत्रकार ने लगाए हुए क्या घटादयः ये धातवः सन्ति तेभ्यः शब् विकरणोऽपि भवतु घटेते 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 घटन्ते इत्यादयः एतेपि भवन्तु पुनश्च एतेषां मित्वमपि भवतु तस्य प्रयोजनम् अन्यत्र अस्ति किं घटादयो मितः णिचि परतः ह्रस्वः यदि एतान् धातून् सः स्वीकृत्य केवलं तत्र णिच् प्रकरणे एव पठेत् तत्रैव घटादयो मितः इति अपि वदेत् प्रकृते न वदेत् तर्हि तु अणिजन्तानां घटादीनां शब्विकरणानां रूपाणि यानि शब्विकरणानि यानि रूपाणि अपेक्षितानि तेषां प्राप्त्यर्थम् अपि भिन्नम् अनुशासनं किंचन करणीयं भविष्यति खलु मतलब कि अलग से सूत्र और बनाने पड़ते अथवा इनको और जगह भी शब्दीकरण के लिए इन्हें कहीं और जगह भी रखना पड़ता तो ये सूत्रकार का कौशल है और यही लाघव है इसलिए वे घटादिगण को यहाँ पर भुआदिगण में पढ़ करके शब्द विकरण का भी संधान कर रहे हैं और णिच के परे रहते हुए इनको मित बना करके जहां णिच आएगा वहां इसके ह्रस्व का भी बंदोबस्त यही कर दे रहे हैं इति प्रयोजनमस्ति वदतु महोदय महोदय क्षम्यतां महोदय किञ्चित् भिन्नं चिन्तनं महोदय यदि यदि घटादि मित् अत्र न स्थापिता हाँ, धातु धातु एते सर्वे धातवः मूलतः तो उपवादिगणीय हाँ, यदि घटादियो मित् इति घटादि अंतर्गणा भवादि गणे अंतर्भूत न भवति हाँ, तर्हि तर्हि अपि हम्म, यः शप् प्रत्यय परतः हम्म, अस्ति चेत् रूपाणि प्राप्नुवन्ति ते तो सिद्ध्यन्ति न महोदय कथं कुत्र सिद्ध्यन्ति यदि कस्मिन् गणे भवान् स्थापयिष्यति एतान् धातून् यदि भवादिगणे न स्थापितवान् न तेन न न शप् न न सेत्स्यति न न महोदय भवादि गणे सन्ति हाँ किंतु घटादियो मित् इति यः गणसूत्रम् अस्ति हाँ यः यः गणसूत्रं पृथक्तया उक्तः घटादिमित् इति सूत्रं भवादि गणे अंतर्भूत न भवेत् इति अहं चिन्तनं कृतं महोदय एक क्षण पहले तो मैं ये स्पष्ट कर लूं थोड़ा सा भूल रहा हूँ घटादयो मितः कस्य गणस्य सूत्रमस्ति णिच् अ, हाँ आमां महोदय घटादियो मित् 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 चुरादिगणस्य मित् गणसूत्रमस्ति खलु चुरादिगणे अस्ति महोदय किन्तु किन्तु सूत्रं भवादिगणे पाठितम् तासि कौमुद्यां च पाठितं परंतु कौमुदी वस्तुतः घटादयो मितः किस गण का सूत्र है घटादियो मित् तो महोदय भवादिगण भुआदिगणस्य अस्ति खलु आम् आम् हाँ, तदर्थमेव महोदय एते सर्वे धातवः मितां भवादिगणे ह्रस्वः अष्टाध्याय्यः सूत्रमस्ति सम्यक् हाँ मितां ह्रस्व अष्टाध्यायीसूत्रमस्ति इदानीं वदतु भवान् पुनः वदतु अहम् एवं चिन्तनं कृतं महोदय अहम् एवं या चिन्तनं कृतवान् इति वदतु कृतवान् हम्म, कृतवान् हम्म, इत्युक्ते ये धातवः हम्म, घटादि घटादय इति हम्म, अंतर्भाविता सन्ति घट हाँ, आदि गण इति यः गणसूत्रमस्ति तस्य चिन्तनं भवादिगणे
आवश्यकता वा न वा। अस्तु, तत्र भवतां मतं यद् उक्तवान् खलु भवान् अनन्तरं यत् समाधानं मया उक्तं तस्य उपरि भवतः यत् चिन्तनमस्ति, ऐसे नहीं ऐसे भी हो सकता था, तद् बोधयतु किञ्चित्। हाँ, इत्युक्ते महोदय यदि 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 अ, घटादेव मित् इति सूत्रं भवादि घटादयो गणे मितः इति अस्ति सूत्रं, मित इति घटादयो हाँ मितः। मित इति सूत्रं हम्म, भवादि गणे हम्म, न अस्ति, हम्म, तर्हि ये धातवः भवादि गणीय गणीया सन्ति हम्म, तेषां कृते शप् प्रत्यय परे हम्म। यानि रूपाणि हम्म। अपेक्षितानि तानि रूपाणि सिद्ध्यन्ति एव महोदय। हाँ, भवतः सर्वाणि अपि घटादिगणे विद्यमाने गणे विद्यमानाः सर्वेपि धातवः दृष्टाः खलु। दृष्टा महोदय। हाँ, तर्हि भवतः कथनम् एतावदेव अस्ति खलु कि घटादयो मितः यदि भवादिगणे नास्ति सूत्रं तदापि ते एते धातवः सेत्स्यन्ति इति खलु। आम् आम् महोदय, मम मम विचारः अस्ति घटादि इति यः गणः अस्ति सः भिन्नरीत्या किमर्थं न स्थापितः। हाँ, तर्हि एकमनुसन्धानम् यतो अत्र इतोपि करणीयम्। यतोहि अस्य अस्य प्रभाव निचि परे दृश्यते न महोदय। सत्यं अतः सत्यं। वस्तुतः निच् प्रसंगे अस्य प्रयोगः अस्ति। णिच् प्रसङ्गे एव घटादयो मितः इति सूत्रं पठनीयम् इति खलु भवान् वदति। आम्, निच् प्रसङ्गः अस्ति चेत् महोदय तत्र गण विकरण प्रत्ययस्य प्रयोगः एव नास्ति। हाँ, हाँ, अस्ति हाँ, महोदय, नास्ति न महोदय। हाँ, न न, तेन किम्, तेन भवान् घटादयो मितः इति सूत्रम् अत्र वा पठतु तत्र वा पठतु, आम् आम्, णिचा तु सम्बन्धः नास्ति खलु अस्माकं विचारस्य। किन्तु महोदय तस्य तस्य प्रयोजनं तु वस्तुतः निच् प्रसङ्गे एव न महोदय। अस्ति, अङ्गीकरोमि णिचि परतः, परन्तु भवान् किं वदन्, प्रयोजनं तस्य अस्ति णिचि परतः। भवान् एतदपि उक्तवान् खलु कि घटादयो मितः ये सूत्र भुआदिगण में न पढ़ेंगे तो भी तो शब्दीकरण वाले भी रूप सिद्ध हो जाएंगे और णिच के परे रहते हैं ह्रस्व भी हो जाएगा अगर यहाँ से बाहर ले जाकर के उस सूत्र को पढ़ते हैं इति खलु हाँ भवान् हाँ वदन् अस्ति। हाँ हाँ हाँ, समीचीनम्। तदर्थं इदानीम् वदति। एकम् अनुसन्धानम् अत्र वदामि भवतः कृते। भवान् घटादयः ये धातवः सन्ति तेषु धातुषु मितां ह्रस्वः इति एकं त्यक्त्वा अन्यत् किमपि मित् कार्यम् अपेक्षितं भवति वा इति अनुसन्धानं करोतु रिक्ते काले। अवगतवान्? अवगतवान् महोदय। तत्र अग्रिमं सूत्रम् अस्ति न महोदय, नमुल् प्रत्यय कृते। हा, तत्रापि महोदय निच् कस्मात् अग्रिमं प्रत्यय सूत्रम्? मितां ह्रस्व। हा, अत्र पश्यतु, तिष्ठतु। मितां ह्रस्वः, हा, चिण्णमलोर्दीर्घोऽन्यदृश्यां किं कथयति? अत्रापि महोदय मूलतः तो प्रसंग निच् एव न महोदय, चिन् परे नम्लो परे न महोदय। णिच्, हा अस्तु। एतत् एतत् सूत्र द्वे एव महोदय, घटादि अचि यः। ह्रस्वः, एकक्षणं। हा, अत्रापि णिचः एव प्रसङ्गः अस्ति। चिण्णमलो णिच्, दोषोणौ से णिच की अनुवृत्ति है क्या? अच्छा अच्छा, ठीक है। ये दो ही तो सूत्र है ना महोदय, हाँ, ठीक है ठीक मिताम ह्रस्व पिच ये वाला। है। तो मम प्रश्न केवल महोदय मम मनसि हम्म, कश्चन विचारः हम्म। गतः, अतः अहं पृच्छामि महोदय। अच्छा, अत्र पश्यामः, घटादयो मितः इति सूत्रं महोदय यथा, अत्र अत्र महोदय यथा ज्ञादान् धातु अस्ति न महोदय, न्या अवबोधने, हाँ हाँ, न्या अत्र अवबोधने कौमुद्यां का। कौमुद्यां घटधातोः अत्र अत्र पश्यतु, घटादयो शितः इत्यपि अस्ति। मितः हाँ, कहाँ है कहाँ है कहाँ है कहाँ है? मिता इसके महोदय तद् अनन्तरम् एव मिता अस्ति। आ- आदिमा यः धात्वः अस्ति नित्वरा पर्यन्तं ते शिता अस्ति। संख्यां वदतु, घटधातु संख्यां वदतु, घट् महोदय, कौमुदी संख्यां वदतु। घट् इति एकनिमिषं महोदय, अत्रैव अस्ति महोदय। अस्य प्राक् महोदय व्यथोलिटि इति महोदय उपरि कौमुदी इति दत्तं न महोदय, 2353 पूर्वं सूत्रम् उद्घाटयति महोदय, अत्र महोदय दत्तं घटादेव।
घटसङ्घाते हाँ घटचेष्टायां हाँ अत्र अस्ति पश्यतु मितां घटपद हाँ। परस्वर। अच्छा इदानीं घटादयो मितः इति सूत्रं कुत्र अस्ति? अत्रैव अत्रैव अस्ति महोदय। घट अत्रैव अस्ति महोदय। घटादेव मित् इति वक्ष्यमाणे मित् अग्रे वक्ष्यते, कुत्र वक्ष्यते? वक्ष्य अहं मन्ये महोदय चुरादिगणे महोदय। महोदय अष्टाध्यायी.com मध्ये यः गणसूत्रमस्ति न तत् न न भवान् आदौ एतत् कन्फर्म् कृत्वा आगच्छतु। घटादयो मितः पाणिनिना कस्मिन् गणे सूत्रं पठितमस्ति? घटादेव मित् महोदय अहं पश्यतु अत्र महोदय अस्मिन् भवादिगणे कुत्र यतोहि अत्र कुत्र कुत्र घट तद् वदतु। एतत्तु एषा पङ्क्तिः अस्ति घटादयो मित् इति वक्ष्यमाण नाम आगे बोला जाएगा जो। महोदय घटादेव मित् यः षित् अस्ति न महोदय अग्रिमं सूत्रं। हाँ हाँ तत्र वा पश्यामः। हा तस्य अनन्तरं दत्तं महोदय। एकक्षणम् एकक्षणम्। यत्र यत्र मित् मित् इति हाँ, अत्र अस्ति धातवः। घटादेः शीतः। हा चेत् अग्रे अग्रे महोदय अत्र अग्रे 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 य अग्रे अग्रे एते सर्वे धातवः महोदय। हा, एते सर्वे धातवः। घटादयः गणसूत्रं गणसूत्रं अत्र अपि ज्ञामारन्तोष अस्मिन् अस्य धातोः अपि अग्रे महोदय अग्रे चलि कम्पने अपि अग्रे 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 स्वन् अपि अग्रे महोदय। यमो परिवेशने फण्गतो हा फण्गतो इति प्राक् महोदय अहं मन्ये। अत्र कुत्रचित् एकनिमिषं महोदय परिवेशने एतावति भागे तु न पश्यामि। महोदय महोदय अन्य कार्यमस्ति, धन्यवादः। अस्तु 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 भवन्तः गच्छन्तु, अहं रिकार्ड् स्थापयिष्यामि। अत्र अद्यतनपाठविषयकः कोऽपि प्रश्नः अस्ति चेत् नास्ति लक्ष्मीमहोदय नास्ति। विजयलक्ष्मीमहोदय अस्तु अस्तु तर्हि अन्य गन्तुमर्हन्ति, वयं किञ्चित् चर्चां कृत्वा समापयिष्यामि। अस्तु धन्यवादः। अस्तु अस्तु नमः धन्यवादः महोदय। नमः नमः। वदतु महोदय कुत्र अस्ति घटादेव मितः? महोदय इदानीं तु अहमेव न। अस्तु तर्हि अग्रिमपाठे भवान् एतद् अन्विष्य आगच्छतु अस्तु कस्मिन् गणे अस्तु अस्ति। अस्तु अग्रे महोदय अग्रिम अहं संवे अस्तु अस्तु स्थापयिष्यामः महोदय चिन्ता स्थापयिष्यामि। अस्तु महोदय। ततः गमादीनां को अस्तु अग्रिमप्रश्नान् भवतः अग्रिमपाठे स्वीकरिष्यामि। अस्तु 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 धन्यवादः महोदय बहवः धन्यवादः। नमो नमः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सर्षिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः एवञ्च अमरकोश इत्याख्यस्य ग्रन्थस्य एषः कथितः पञ्चविंशो वा चतुर्विंशो वा एकक्षणम् आम् पञ्चविंशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमविषयमादाय उपस्थितः भविष्यति। नमो नमः।